नमस्ते। नमस्ते आचार्य। नमस्ते। नमस्ते। नमस्ते महोदय। श्री गुरुभ्यो नमः। हरिः ओम। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ओम सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। ओम जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽपि नेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। गतवर्गे भगवतः श्रीकृष्णस्य रासलीला विषये वयं श्रुतवन्तः। तस्मिन् सन्दर्भे राजा परीक्षित् कञ्चन प्रश्नं पृच्छति। वयं सर्वदा वदामः मर्त्यावतारस्त्विह मर्त्यशिक्षणम्। भगवतः मर्त्यरूपेण अवतारः न केवलं राक्षसानां संहाराय मर्त्यानां शिक्षणाय। कथं भवेत् इति अस्मान् शिक्षयितुं भगवान् अवतरति। तर्हि तादृशः कृष्णः यदि अपररात्रिषु चंद्रोदय प्रसंगेषु एवं गोपिकास्त्रीभिः क्रीडति गायति तैः सह नृत्यति तर्हि किं वा शिक्षयति अस्मान्? तादृशः यः अस्मान् बोधयितुम् एव अस्मान् उद्धर्तुमेव अस्मान् शिक्षयितुमेव अवतीर्णः भगवान्, सः किं वा अस्मान् बोधयति? किमर्थम् एवं भगवान् करोति? तर्हि एनं कृष्णं दृष्ट्वा अन्येपि जनाः पुनः एतादृशानि एव कार्याणि कुर्वन्तः भवन्ति, दुष्टाः भवन्ति खलु। तत्र शुकमुनिः वदति, तेजीयसां न दोषाय वह्नेः सर्वभुजो यथा। तदा कानिचन कर्माणि तेजोवतां पुरुषाणां कृते दोषाय न भवति। तादृशाः जनाः कुर्वन्ति, श्रेष्ठाः जनाः तेजीयांसः जनाः कुर्वन्ति इति मत्वा यदि वयमपि आचरामः तर्हि वयं क्लेशे पतामः। कानिचन कर्माणि तेषां कृते दोषाय न कल्पते। तत्र उदाहरणं दत्तमस्ति, वह्नेः सर्वभुजो यथा। वह्नेः अपरं नाम अस्ति सर्वभुक् इति, नाम सर्वं भुङ्क्ते। भवन्तः चरु स्थापयन्ति चेत् चरु स्वीकरोति, समिधः स्थापयन्ति चेत् समिधः स्वीकरोति, आज्यं स्थापयति चेत् आज्यं स्वीकरोति, तत्र अग्नौ शवं स्थापयन्ति चेत् शवमपि स्वीकरोति। सर्वभुजः अग्नेः किमपि करोति, तादृशं सामर्थ्यं तस्य। तद्दृष्ट्वा अन्येपि कुर्मः इति चिन्तयितुं न शक्यते।
एवमेव भगवतः भगवान् तावत् अत्यन्तम् अग्निः इव तेजोवान् अस्ति। सः यद्यत् करोति वयं तत् कर्तुं नूनं न शक्नुमः एव। अतः एकं वाक्यमपि अस्ति, धर्मशास्त्रेषु एकं वाक्यं श्रूयते, अनुष्ठितञ्च यद्देवैः मुनिभिः यदनुष्ठितं नानुष्ठेयं मनुष्यैस्तु उक्तं कर्म समाचरेत्। देवाः प्रायः बहूनि दुष्कराणि कर्माणि कुर्वन्ति, तानि सर्वाण्यपि अस्माभिः अनुष्ठेयानि इति नियमः नास्ति। अस्तु, इदानीं भगवान् कृष्णः रासलीलां कृतवान् इति कोऽपि युवा चिन्तयति अहमपि एवं कर्तुं शक्नुयाम् इति चिन्तयति। तस्य कृते अस्माकं एकः प्रतिवादः वर्तते। कः इत्युक्ते कृष्णः एवं गोपिकास्त्रीभिः सह नर्तनं कृतवान् इति कारणेन भवान् इच्छति चेत् भगवान् श्रीकृष्णः गोवर्धनपर्वतमपि उद्धृतवान् अस्ति, किं कर्तुं शक्यते भवता? भगवान् श्रीकृष्णः अरण्ये यः अग्निः उत्पन्नः दवाग्निः इति वदामः, तं दवाग्निं पीतवान्, किं कर्तुं शक्नोति भवान्? न न तादृशं न शक्नोमि। तर्हि एतादृशं किमर्थं कर्तुं शक्यते भोः? अपि च एतत् सर्वदा अस्माभिः वास्तविकस्थितिः का अस्ति? एतत् सर्वं यदि वादः भवति तर्हि प्रतिवादः, तर्हि वास्तविकस्थितिः का अस्ति? तर्हि एवं चिन्तयामः, कृष्णस्य वयः किम् आसीत्, गोपिकास्त्रीणां वयः किम् आसीत्, ज्येष्ठाभिः गोपिकास्त्रीभिः सह कश्चन बालकः क्रीडति, तर्हि किं द्रष्टुं शक्यते? अत्र कः दोषः दृश्यते? यदि दोषं भवान् पश्यति तर्हि प्रायः भासते तत्र कृष्णे वा दोषः नास्ति, गोपिकास्त्रीषु वा दोषः नास्ति, मम दृष्टौ दोषः अस्ति। यः जाण्डीस् रोगेण ग्रस्तः वर्तते तस्य कृते दृष्टः सर्वोऽपि पदार्थः, शङ्खः, श्वेतः शङ्खः दृष्टश्चेदपि पीतः इति तस्य कृते भाति। अतः दोषः, कामः अस्माकं हृदये अस्ति। अस्माकं हृदये स्थितं कामं स्वीकृत्य कृष्णस्य उपरि स्थापयामश्चेत् कथं वा चलति? अतः एतादृशाः प्रश्नाः, आक्षेपाः अवश्यं कर्तुं न शक्यन्ते इति अवश्यम् अस्माभिः प्रथमतः ज्ञातव्यमस्ति। इति एवमादयः विषयाः अपि मध्ये मध्ये तत्र परीक्षिन्महाराजः निरन्तरं पृच्छति। अतः एव तत्र उक्तमस्ति, आरम्भदिने एव उक्तमस्ति, वासुदेवकथा प्रश्नः पुरुषां स्त्रीन् पुनातिः वक्तारं पृच्छकं श्रोतॄन् तत्पादसलिलं यथा इति प्रथमदिने एव मया कश्चन श्लोकः श्रीमद्भागवतादिव उद्धृत्य अत्र प्रदर्शितः आसीत्। अत्र सर्वत्रापि कथासु नाम वयं वदामः खलु वादः जल्पः वितण्डा इति। तत्र वादः तस्य स्वारस्यं किमित्युक्ते तत्त्वनिर्णयः तत्र भवति, वस्तुतत्त्वनिर्णयः तत्र भवति, परन्तु तत्र पृच्छकः कः इति प्रथमः भवति। यदि अहं जयं प्राप्तुम् इच्छामि इति मत्वा तत्र आगत्य प्रश्नः क्रियते चेत् तस्य उत्तरं भिन्नं भवति। बुभुत्सया तत्त्वजिज्ञासया अहं शिष्यः भूत्वा पृच्छामि कृपया वदन्तु इति चेत् तत्र उत्तरं भिन्नं भवति। परीक्षिन्महाराजः तादृशं प्रश्नं पृष्ट्वा अस्माकं सर्वेषां कृते महान्तम् उपकारं कृतवान् इत्यपि वयं ज्ञातुं शक्नुमः। एवं श्रीकृष्णः गोकुले तत्र वृन्दावने, इदानीं तावत् वृन्दावने वर्तते, वृन्दावने गोपिकास्त्रीभिः सह नृत्यति, गावः चारयति, वेणुगानं करोति, एवं रीत्या
तस्य कालः गच्छति स्म। तस्मिन् सन्दर्भे कंसेन प्रेरितः अक्रूरः मथुरापुरं नाम बृन्दावनं प्रत्यागच्छत्। कदाचित् कंसः आहूय उक्तवान् तत्र बृन्दावने कृष्णः अस्ति, वसुदेवदेवक्योः पुत्रः तत्र अस्ति इति मया श्रुतमस्ति, अतः भवान् गत्वा तम् आह्वयतु, तम् आनयतु। वस्तुगत्या तस्मिन् यस्मिन् दिने सायङ्काले कंसः उक्तवान् तस्मिन् दिने रात्रौ अक्रूरः निद्रामेव न कृतवान्। कथञ्चित् तां रात्रिं सः यापितवान्। किमर्थम्? औत्सुक्यं, कदा वा अहं भगवन्तं श्रीकृष्णं पश्यामि इति रथमास्थाय प्रययौ नन्दगोकुलम्। सः नन्दगोकुलं प्रति प्रयाणं कर्तुम् आरभते। तस्मिन् सन्दर्भे सः वस्तुगत्या कंसस्य कृते धन्यवादान् अर्पयति। कंसो बताद्य आकृतमेत्यनुग्रहं द्रक्षेऽङ्घ्रिपद्मं प्रहितो मुना हरेः कृतावतारस्य दुरत्ययं तमः पूर्वेतरन् यन्नखमण्डलत्विषा। कंसस्य कृते धन्यवादान् अर्पयति। भूरि अनुग्रहं मयि कंसः कृतवान्। किमर्थमित्युक्ते द्रक्षे अङ्घ्रिपद्मं हरेः, भगवतः श्रीकृष्णस्य पादकमलं द्रष्टुं कञ्चन अवकाशं मम कृते सः कल्पितवान् अस्ति। किं भवति तस्य पादकमलस्य दर्शनेन? श्रीकृष्णस्य पादकमले पश्यामश्चेत् किं भवति, किं फलं लभ्यते? पूर्वे ये आदिमाः वर्तन्ते, चतुर्मुखादयः देवाः, ते अपि स्वकीयकार्याणि तस्य पादकमले स्मृत्वा एव कुर्वन्ति चेत् किं वा तत्र पुण्यमस्ति, किं वा तयोः पादकमलयोः सौन्दर्यमस्ति इति वयम् ऊहितुं शक्नुमः। तत्र अष्टाङ्गयोगः इति वदामः। यमः, नियमः, आसनं, प्राणायामः, प्रत्याहारः, धारण, ध्यानं, समाधिः। ध्यानम् एवम् अपि उक्तमस्ति, धारणा एवं ध्यानं। धारणं नाम इदानीं ध्यानं नाम भगवतः समग्रस्य स्वरूपस्य चिन्तनं, स्वहृदये भगवतः समग्रस्य स्वरूपस्य चिन्तनं, तत् ध्यानं भवति। परन्तु एतत्तु बृहत् टास्क् भवति। एकदैव समग्रस्य भगवतः स्वरूपम् इति कल्पयितुं न शक्नुमः। भगवतः स्वरूपस्य चिन्तनम् इत्युक्ते कस्याश्चन प्रतिमायाः मनसि कल्पनम्, अथवा कुत्रचित् वयं तिरुपतिं प्रति गच्छामः, तत्र श्रीनिवासस्य मूर्तिं पश्यामः, तामेव मूर्तिं हृदये कल्पयामः इत्यपि नास्ति। मम मतम् एवमस्ति, अत्र वयं तत्र तत्र प्रतिमाः पश्यामः, भगवान् एवं भवति इति एवं पुराणेषु शास्त्रेषु तत्र तत्र पठामः, तस्य वर्णः एवं भवति इति शृण्मः। तदनन्तरं यदा अहं ध्यान अवस्थायां मग्नः भवामि, तस्मिन् सन्दर्भे सा प्रतिमा मया एव निर्मिता स्यात्। सा प्रतिमा विश्वकर्मणा निर्मिता प्रतिमा न, मया मम संस्कारैः मम प्रयत्नेन निर्मिता सा प्रतिमा अस्ति। कोऽपि एकदा एव प्रतिमां तत्र चित्रे अथवा भित्तौ रचयितुं शक्नोति वा? न खलु। प्रथमं मुखं रचयति, अनन्तरं वक्षस्थलं रचयति, अथवा प्रथमं पादौ रचयति, एवं रीत्या गच्छति।
उभयतापि भवति, ध्यानमपि तादृशमेव भवति। आपादमौलिपर्यन्तं पादम् आरभ्य शिरः पर्यन्तं भगवतः स्वरूपस्य चिन्तनं कर्तव्यं। परन्तु एकदैव साक्षात् भगवतः प्रतिमायाः चिन्तनम् अस्माभिः कर्तुं न शक्यते। तर्हि किं कर्तव्यम्? आरम्भिकस्तरे केवलं पादयोः एव चिन्तनं कर्तव्यम्। तौ पादौ कथं वर्तेते इत्युक्ते, यदा अहं ध्यानावस्थायाम् उपविष्टः अस्मि, प्राणायामादिकं कृत्वा आसनादिकं संसाध्य, आसनविषयेपि किञ्चित् वक्तव्यम् अस्ति। सर्वेपि सर्वदा भ्रान्ताः भवन्ति। आसनं नाम किं, कस्मिन् आसने उपवेष्टव्यं, बहवः प्रश्नाः भवन्ति। इदानीं यदा उदाहरणार्थम् इदानीं कृष्णस्य ध्यानं, तदा कस्मिन् आसने उपवेष्टव्यम्, अथवा दुर्गायाः ध्यानं कस्मिन् आसने उपवेष्टव्यं, स्त्री चेत् कस्मिन् आसने उपविशेत्, पुरुषश्चेत् कस्मिन् आसने उपविशेत्। एवं बहवः प्रश्नाः सर्वदा भवन्ति आसनस्य विषये। परन्तु आसनस्य विषये पतञ्जलिः उक्तवान्, स्थिरसुखं यस्मिन् आसने वयम् उपविशामश्चेत् ध्येयमूर्तेः स्मरणं चिन्तनं निरन्तरं भवति। एवम् उपविशेन वयं सुखेन उपवेष्टुं शक्नुमः। कोऽपि उक्तवान् वीरासने उपवेष्टव्यं, बलात्कारेण वीरासने उपविष्टवान् अस्ति, ध्यानसमनन्तरं ततः उत्थातुमेव न शक्नोति, पुनः तं साक्षात् चिकित्सालयं प्रत्येव नेतव्यं भवति। तादृशम् आसनं कदाचिदपि न कर्तव्यम्। यस्मिन् आसने उपवेशेन अस्माकं देहस्य आयासः, पीडा, वेदना कुत्रापि न भवेत्। भवन्तः भूमौ वा उपविशन्तु, आसन्दे वा उपविशन्तु, कुत्र वा उपविशन्तु, उपवेशनार्थम् एवमेव इति नास्ति। उक्तमस्ति वस्तुगत्य चेलाजिन कुशोत्तरमिति उक्तमस्ति। एवमेव उपवेष्टव्यमिति कोऽपि नियमः नास्ति। यत्र आहत्य तात्पर्यं किम्? अहं सुखेन वेदनां विना पीडाम् अननुभवन् यत्र उपविशामि तत् आसनं भवति। यस्मिन् आसने वीरासनं वा भवतु, पद्मासनं वा भवतु, स्वस्तिकासनं वा भवतु, तत् अस्माकम् इष्टं। तस्मिन् आसने उपविश्य भगवतः स्वरूपस्य चिन्तनं कर्तव्यम्। यदि एकवारं चक्षुषी निमील्य बाह्यप्रपञ्चं विस्मृत्य प्राणायामं कृत्वा आसने उपविश्य भगवतः ध्यानं करोति, तर्हि कीदृशं ध्यानं तद्भवेत् इत्युक्ते, भगवतः कृष्णस्यैव इति नास्ति, सामान्यध्यानविषये वक्तव्यं चेत् भगवतः यस्य ध्येयरूपस्य ध्यानं वयं कुर्मः, तत्र पादौ भगवान् मम हृदये एकं मण्टपम् अस्ति, अथवा मम हृदये एकम् आसनमस्ति इति कल्पयामि। तस्मिन् पीठे सः आगत्य तत्र तिष्ठति। यदा तिष्ठति सः, किञ्चित् यदा वयं तिष्ठामः किञ्चित् बलात्, नाम शक्तिम् उपयुज्य तत्र तिष्ठामः खलु। यदि भगवान् एवं तिष्ठति, तत्र भगवतः नखाः भवन्ति, पादेषु नखाः भवन्ति। नखाः अत्यन्तम् अरुणिमाः भवन्ति, रक्तवर्णोपेताः भवन्ति, अथवा वस्तुतः वक्तव्यं चेत् कथं भवन्ति इत्युक्ते, बालसूर्यः भवति खलु, इदानीमेव उदयमानः सूर्यः अस्ति, तस्य वर्णः कथं भवति तथा तस्य नखानां वर्णः, नखेभ्यः कश्चन प्रकाशः बहिः आगच्छति, तादृशः प्रकाशः तत्र बहिः आगच्छन् अस्ति। तेन प्रकाशेन ततः पूर्वं मम हृदये महान् अन्धकारः आसीत्। यदा भगवान् तस्मिन् हृदयमण्टपे आगत्य तत्र स्थितः भवति, तिष्ठति, तत्र नखात् निस्सरमाणेन प्रकाशेन मम हृदये विद्यमानः सर्वोऽपि अन्धकारः ततः निर्गच्छति। यथा सूर्यस्य उदयेन क्रमशः अन्धकारः निर्गच्छति, तथा
मम हृदये विद्यमानः सर्वोऽप्यन्धकारः निर्गच्छति इति मनसा अस्माभिः चिन्तनीयम्। यदि तस्य मुखकमलम् अहं चिन्तयामि, गतवर्गे एव मया उक्तं, वीरयोषितां ध्वंसनस्मिता इति, तस्य स्मितं, तस्य मन्दहासः, तस्य मन्दहासस्य चिन्तनम् एवं भवेत्। यदि तस्य मन्दहासम् अहं कल्पयामि, तस्य मन्दहासयुक्तस्य मुखस्य दर्शनेन मम जीवने एतावत्पर्यन्तं ये केचन क्लेशाः अनुभूताः, कोऽपि मां निन्दितवान् अस्ति, बहु अहं क्लेशम् अनुभवन् अस्मि, तादृशाः सर्वे अपि क्लेशाः भगवतः मन्दहासयुक्तस्य मुखस्य दर्शनेन अपगताः भवेयुः। अपरम् एकम् उदाहरणं वक्तव्यं चेत्, माता, एका माता अस्ति, सा बहु कार्यं करोति, प्रातः प्रभृति रात्रिपर्यन्तं बहु कार्याणि करोति, कृत्वा कृत्वा देहायासः जातः अस्ति। एषा यदा शय्यां प्रति आगच्छति निद्रां कर्तुं, ततः पूर्वमेव शिशुः शयितः अस्ति। भवतु भगवतः अनुग्रहेण मम शिशुः अपि शयितः अस्ति। यदि अहमपि निद्रां करोमि प्रातः पर्यन्तं, तर्हि मम देहायासाः सर्वेपि निर्गताः भवन्ति इति मत्वा विश्वासेन सः शय्यां प्रति आगच्छति। सर्वत्र देहे वेदना अनुभूयते। अस्मिन् सन्दर्भे यदि निद्रा भवति महान् आनन्दः भवति इति मत्वा, इति निश्चित्य यदा शय्यां प्रति आगच्छति, यदि एवं कल्पयामः, तस्मिन् सन्दर्भे सः शिशुः इदानीं जागृतः भवति। किं कर्तव्यम्? महान् कोपः अथवा किमपि कर्तुं न शक्यते, मम शिशुः खलु। परन्तु उत्थितः एव सः शिशुः मातुः मुखं दृष्ट्वा यदि एकवारं मन्दहासं करोति इति कल्पयामः, तेन मन्दहासेन प्रायः तस्याः मातुः सर्वे अपि क्लेशाः, सर्वाः अपि पीडाः परिहृताः भवन्ति न। प्रायः आरात्रं निद्रां करोति चेदपि एवं रीत्या सा फ्रेश् न भवति, यत् तस्याः शिशोः मुखदर्शनेन सा एवं पुनः शक्ति संपन्ना भवति। तथा भगवतः ध्यानावस्थायां भगवतः मन्दहासयुक्तस्य मुखस्य दर्शनेन अस्माकं जीवने अनुभूताः सर्वेपि क्लेशाः अस्माकं परिहृताः भवेयुः। एतत् सर्वं यदि अस्माकं हृदयकमले चिन्तयामश्चेत् भवति चेत्, यदि तस्य साक्षात् दर्शनं, कथं वा औत्सुक्यं स्यात्। प्रपञ्चे सामान्यतः एवं भवति, कश्चन सिनेमा हीरो अस्ति, सः मम अत्यन्तम् इष्टः अस्ति, बहूनि चित्राणि तस्य नायकस्य चित्राणि दृष्टवान्, स्क्रीन् मध्ये बहुवारं दृष्टवान् अस्मि। कदाचित् कुत्रापि सः दृश्यते चेत् अरे अद्भुतम् इति औत्सुक्यं भवति, पुनः अग्रे गत्वा तेन सह सम्भाषणं कर्तव्यं। परन्तु समस्या का अस्ति इत्युक्ते, अत्र सः यदा स्क्रीन् मध्ये दृष्टः आसीत् बहु सुन्दरः आसीत्, इदानीं यदा साक्षात् पश्यामि तावान् सुन्दरः नास्ति सः, मेकअप नास्ति खलु इदानीं। परन्तु भगवतः विषये तथा स्थितिर्नास्ति। हृदये या मूर्तिः कल्पिता मया चिन्तिता, एवं तस्य मन्दहासः भवेत् इति चिन्तितं, परन्तु यदा साक्षात् पश्यामः, साक्षात् मन्दहासयुक्तं मुखं पश्यामः, साक्षात् तस्य पादकमलं पश्यामः, तर्हि कियान् वा सन्तोषः अस्माभिः अनुभोक्तुं शक्यते।
तं सर्वमपि विषयं हृदि कृत्वा सः जानाति कंसः अत्यन्तं दुष्टः अस्ति, कृष्णस्य मातापितरौ सः कारागृहे बन्धितवान् अस्ति, सर्वं जानाति चेदपि कंसस्य अनुग्रहः इति वदति। किमर्थम् इत्युक्ते द्रक्षेऽङ्घ्रिपद्मं प्रहितो मुनाहरेः, अस्य कारणेन, कंसस्य कारणेन भगवतः पादारविन्दम् अहं द्रष्टुं शक्नोमि इति मत्वा इति सञ्चिन्तयन् कृष्णं स्वपल्कतनयोध्वनि रथेन गोकुलं प्राप्तः सूर्यश्चास्तगिरिं नृपा। यदा सः बृन्दावनं प्रत्यागतवान् तस्मिन् सन्दर्भे सूर्यः अपि अस्तं गच्छन् आसीत्। तर्हि कृष्णः तदा एव गाः स्वीकृत्य बृन्दावनं प्रतिनिवृत्तः आसीत्। तत्र कालिन्द्याः यमुनानद्याः तीरे सः श्रीकृष्णस्य पादानां चिह्नानि पश्यति। दृष्ट्वा तद्दर्शनाह्लादविवृद्धसम्भ्रमः प्रेम्णोत्थरोमाश्रुकुलालुलेक्षणः रथादवस्कन्द्य ततेष्वचेष्टता प्रभोरिमान्यङ्घ्रिरजांस्यहो इति। यदा सः तत्र श्रीकृष्णस्य पादचिह्नानि दृष्टवान् झटिति रथात् अवतरति। प्रेम्णा उत्थरोमा, तत्र रोमाञ्चः जातः तस्य। नेत्रयोः आनन्दाश्रु पतति। तादृशः अक्रूरः तेषु अचेष्टत। सः रोल् इति वदन्ति खलु, तद्वत् तत्र मम प्रभोः अङ्घ्रिरजांसि तस्य पादस्पर्श धूलयः, तासु धूलिषु अहं स्नानं करोमि इति मत्वा तत्र निमग्नः भवति। भक्तिर्नाम एतादृशी भवति। भक्त्या जनाः नृत्यन्ति, हसन्ति, गायन्ति, उन्मादवत् नृत्यन्ति। एतत् सर्वं भक्तेः महिमा भवति। तथा सः सर्वम् अनुभूतवान्। तदनन्तरं सः वृन्दावनं प्रविश्य श्रीकृष्णस्य गृहमपि पृच्छन् पृच्छन् कुत्र अस्ति इति वृन्दावनं तत्र गृहं गतवान्। तदा श्रीकृष्णः तस्य आतिथ्यं कृतवान् इत्यादि विस्तारेण कृतमस्ति। तदा अक्रूरः एवं कृष्णः अनयोः मध्ये संवादः जातः। किमर्थम् इमम् अंशमहं स्वीकृतवान् इत्युक्ते संवादः नाम कथं भवेत्। अहम् उक्तवान् कस्मिंश्चन दिने अहम् उक्तवान् आतिथ्यं कथं कर्तव्यं, कोऽपि अस्माकं गृहं प्रति अतिथिः आगच्छति चेत् तेन सह सम्भाषणं कर्तव्यम् इति उक्तवान्। तर्हि सम्भाषणं नाम कीदृशं भवेत्। कृष्णः अक्रूरं पृच्छति, क्षेमः किं तव? प्रथमं तस्य क्षेमं पृच्छति, भवान् कथमस्ति, कुशली अस्ति वा? पिता च कुशली किम् इति अन्वयः। पितापि कुशली अस्ति किम्? भवतः जीवनं कथं चलति, भवतः वेतनं कथम् आगच्छति, भवतः अधिकारी कथमस्ति इत्यादिकं सः न पृष्टवान्। सः पृष्टवान् स्वाध्याय तीर्थाप्लुति स्वर्गाराधन मुख्य शोभन कृतिः विघ्नोज्झिता वर्तते। भवतः अध्ययनस्य कृते कोऽपि विघ्नः नास्ति खलु? तीर्थक्षेत्रसञ्चारः निर्विघ्नेन चलति खलु? तत्र गत्वा निश्शङ्कं तत्र अवगाहनं कुर्वन् अस्ति खलु? अथवा स्वर्गसाधनार्थं यानि कर्माणि क्रियमाणानि आसन् तानि सर्वाण्यपि निर्विघ्नेन चलन्ति वा? वयं यदि परस्परं मिलामः अस्माकं जीवने केनचन मित्रेण सह, अस्माकं संवादः कथं भवति? इदानीं कृष्णः अक्रूरः अनयोः मध्ये संवादः एवं प्रचलति। कथम् अध्ययनं सम्यक् चलति वा, तीर्थस्नानादिकं सम्यक् चलति वा, स्वर्गप्राप्तये कर्माणि कुर्वन् अस्ति वा,
मनुष्यजन्म सार्थक्यं कर्तुं किमपि प्रयत्नं कुर्वन्नस्ति वा एवं खलु सः पृच्छति। अस्माकं संवादः कथं भवति? भवान् पूर्वं यदा मिलितवान् तदा उक्तवान् एकं सीरियल् पश्यन् अस्मि इति। तत् कथं चलति? विघ्नोज्झिता वर्तते, तत् सीरियल् निरन्तरं प्रचलति खलु, मध्ये स्थापितं वा अथवा किमपि ल्याग् कुर्वन्ति वा इत्यादि विषये वयं पृच्छामः। कदाचिदपि अध्ययनस्य विषये वा तीर्थक्षेत्रसञ्चारविषये वा मनुष्यजन्म सार्थक्यकरणे किमपि कोऽपि उपायः अनुष्ठीयते वा? साक्षात् अग्रे प्रश्नः अस्ति, किं संसारविमुक्तये प्रयतसे? वयम् अस्माकं जीवने कं वा वयं पृष्टवन्तः? अन्यं न। इदानीं पर्यन्तं वा अहं मां प्रत्येव न पृष्टवान्, किं संसारविमुक्तये प्रयतसे? संसारात् अस्मात् बन्धनात् मोक्षः भवेत्, मुक्तिं प्राप्तुं कदा प्रयत्नः कुत्रापि कृतः वा? तदा अक्रूरः वदति, क्षेमस्तावदनन्त। अनन्त इति कृष्णस्य सम्बोधनं। कृष्ण, भवतः पिता क्षेमः, अहमपि कुशली अस्मि, भवतः पिता अपि कुशली अस्ति। किमर्थम् इत्युक्ते सः एकमेव वदति, हृत् सरसिजे यद् यावत् भवान् वर्तते, यस्य हृदयकमले यावत्पर्यन्तं भवान् तिष्ठति तावत्पर्यन्तं सः कुशली एव भवति। क्लेशः कः वा भवति अस्माकं जीवने? किमर्थम् इत्युक्ते वयं सर्वे त्वां शरणं गताः। यत्र कुत्रापि जीवने क्लेशः भवति चेत् तस्य क्लेशस्य कृते दावानलः इव तं क्लेशं भवान् नष्टं करोति इति चेत् अस्माकं को वा क्लेशः? परन्तु तव पितुः एका एव चिन्ता अस्ति। का चिन्ता अस्ति? सः स्वयमेव वदति, वसुदेवः, अहं कृष्णस्य पिता नास्मि, मम गर्भात् मम पत्न्याः गर्भात् सः न आगतः। यदा सः आगतवान् आसीत् तदा सः किरीटं केयूरं कर्णकुण्डलं सर्वं धृत्वा एव आगतवान् आसीत्। सः मम पुत्रः नास्ति इति सर्वदा वदति। तथापि जनाः किं वदन्ति? अयं वसुदेवस्य पुत्रः। भगवन्तं स्वीकृत्य मम पुत्रः इति वदन्ति खलु। अरे, अनेन पापेन अहं कुत्र वा नरके पतामि इति केवलं क्लेशः। तं क्लेशं विना अन्यः कोऽपि क्लेशः तस्य कोऽपि नास्ति। तदनन्तरम् एवमेव संवादः तत्र प्रचलति। मध्ये कश्चन निश्चयः अपि भवति। रामकृष्णौ मथुरां प्रति प्रयाणं कर्तुं निश्चितवन्तौ। अयं विषयः कयाचन गोप्या ज्ञातः। सा तत्रैव रोदनं कर्तुम् आरभते। सर्वाः अपि गोप्यः आगत्य कृष्णस्य पुरतः रुदन्ति। अस्मान् विहाय भवान् कुत्रापि गन्तुं न शक्नोति। ते सर्वे चतुर्मुखमेव निन्दन्ति। अहो विधातस्तव न क्वचित् दया। तव दया एव नास्ति। किमर्थं? संयोज्य मैत्र्या प्रणयेन देहिनः तांश्चाकृतार्थान् विनियुङ्क्ष पार्थकं विचेष्टितं तेर्भकचेष्टितं यथा। अर्भकाः कुर्वन्ति खलु, बालाः कुर्वन्ति खलु, तद्वत् सः विधिः अपि एवमेव आचरति। बालकाः किं कुर्वन्ति? कुत्रचित् नदीतीरे समुद्रतीरे गच्छन्ति, तत्र सिकताः भवन्ति। सिकतैः एकं गृहं निर्मान्ति, तदनन्तरं झटिति निर्मितं गृहं विनाश्य ततः गच्छन्ति। विधिः अपि एतादृशः एव अस्ति। सः अस्माकं केनचन मैत्रीं योजयति, संयोज्य मैत्र्या मैत्रीं योजयति। अनन्तरं किमर्थं वियोजयति इत्येव वयं प्रायः न जानीमः। केनचन कारणेन अस्मासु वियोगम् उत्पादयति।
अतः दया एव भवतः नास्ति। सर्वेपि अक्रूरस्य समीपे आगतवन्तः। तं पृष्टवन्तः, भवतः नाम किम्? सः भयेन अहम् अक्रूरः इत्युक्तवान्। तव पितुः नाम किम्? सः उक्तवान्, यः कश्चन दण्डः दीयते चेत् मां प्रत्येव यच्छन्तु, मम पितुः पर्यन्तं किमर्थं गच्छन्ति, अत्रैव समापयन्तु। ते वदन्ति, न, दण्डः कोऽपि न दीयते। किमर्थमित्युक्ते इदानीम् अस्माभिः एव शिक्षा अनुभूयते। अस्माकम् अत्यन्तं प्रियतमः कृष्णः अस्मान् परित्यज्य इदानीं गच्छन्नस्ति, तर्हि शिक्षा अस्माभिरेव अनुभूयते। परन्तु अस्माकं प्रश्नः, भवतः नाम कथं सः नामकरणसन्दर्भे कृतवान् अक्रूरः इति? किमर्थं? भवान् तावत् क्रूरः। क्रूरस्त्वम् अक्रूरसमाख्यया स्मृतः। प्रसिद्धः तावत् अक्रूरः इति, परन्तु भवान् गुणेन अत्यन्तं क्रूरः। किमर्थम्? अस्माकं चक्षुषोः यत् फलम् आसीत्, चक्षुषोः फलं किम्? सुन्दरस्य वस्तुनः दर्शनं। तर्हि प्रपञ्चे अतिसुन्दरं वस्तु, मण्डनं मण्डनानाम्, अलङ्कारप्रायाणामपि अलङ्कारप्रायः कोऽपि अस्ति चेत् सः भगवान् श्रीकृष्णः। तादृशं श्रीकृष्णं दृष्ट्वा चक्षुषोः फलं वयम् अनुभवत्यः आस्म, परन्तु इदानीं भवान् तं स्वीकृत्य नयन् अस्ति इति कारणेन भवान् नितरां क्रूरः अस्ति इति मत्वा ताः सर्वाः अपि गोपिकास्त्रियः विसृज्य लज्जां नुरुदु स्म सुस्वरं गोविन्द दामोदर माधवेति। यदा श्रीकृष्णः ततः प्रस्थानं कृतवान् रथमारुह्य, ते सर्वेपि हे कृष्ण गोविन्द दामोदर मुरारे माधव इत्यादि नामानि वदन्तः। कोऽपि आगत्य पृच्छति चेत् तत्र कारणं नास्ति। अरे किमर्थं भवन्तः सर्वेपि रुदन्ति? किं भवतां कृते कृष्णः पुत्रः वा, पिता वा, पतिः वा किमस्ति? किमर्थं तस्य वियोगेन रुदन्ति इति यदि कोऽपि आगत्य पृच्छति, एतासु कारणं नास्ति वक्तुं। परन्तु पतिसुतान्वय बान्धवान् तान् सर्वानपि अतीत्य अस्ति कृष्ण, परन्तु वक्तुं कारणं नास्ति इति कारणेन विसृज्य लज्जां, कारणं नास्ति चेदपि लज्जां विहाय कृष्णस्य विषये ताः सर्वाः अपि रोदनं कुर्वन्ति। अक्रूरः रथम् अग्रे नीतवान्। सः मार्गमध्ये यमुना नद्याः तीरे यदा सूर्योदयः जातः, सूर्योदयात् पूर्वमेव एते प्रस्थिताः, यदा सुस्पष्टतया सूर्योदयः जातः तदा अक्रूरः उक्तवान्, सूर्योदयः जातः अस्ति, मया स्नानं कर्तव्यं, मया अर्घ्यप्रदानं कर्तव्यमस्ति, अहं स्नात्वा आगच्छामि। भवतु कृष्णः, अस्तु आवां रामकृष्णौ आवाम् अत्रैव उपविशावः इत्युक्त्वा तं प्रेषितवान्। अक्रूरः आगत्य तत्र यमुना नद्यां स्नानं करोति। यदा अवगाहनं करोति सः तत्र कृष्णं पश्यति, यमुना नद्यां कृष्णं पश्यति। आश्चर्यचकितः भवति, अरे एतावता रथे उपविष्टः आसीत्, कदा वा अत्र नद्याम् अन्तः आगतवान् अस्ति। पुनः उत्थाय पश्यति, कृष्णः रथे एव तिष्ठति। पुनः इदानीम् अवगाहनं करोति, पुनः निमग्नः भवति। तत्र सः सुस्पष्टतया श्रीकृष्णं दृष्टवान् अस्ति। श्रीकृष्णः एकस्मिन् शेषे सः शयितः आसीत्। सहस्रशिरसं देवं सहस्रफणमौलिनं नीलाम्बरं विसश्वेतं शृङ्गैः श्वेतमिव स्थितम्।
नाम वयम् अनन्तशयनः इति वदामः। भगवतः अनन्तशयनः इति एकं रूपमस्ति। श्रीरङ्गादिषु क्षेत्रेषु यदि गच्छामः तत्र अनन्तशयनः वर्तते। सः अनन्ते शेते, अनन्ते नाम शेषे शेते इति कारणेन अनन्तशयनः। अस्माकम् एतद् अद्य सौभाग्यमस्ति। भारते अद्य वयं सर्वेपि अनन्तपद्मनाभस्य पूजां कृतवन्तः। तस्मिन्नेव दिने काकतालिकरूपेण अद्य अनन्तस्य स्मरणम् अत्र भवति। तत्र अनन्तकथायामपि एवं वर्तते। तत्र धर्मराजः कृष्णः अनयोः संवादरूपेण अनन्तव्रतमाहात्म्यं श्रूयते। तत्र धर्मराजः कृष्णं प्रति पृच्छति, अत्र अनन्तस्य पूजां करोतु इति भवान् वदति, अनन्तः नाम कः अस्ति? तत्र कृष्णः वदति, अनन्तः नाम अहमेव अस्मि, अहमेव अनन्तः इति रूपेण अस्मि। तर्हि तादृशः अनन्तः अक्रूरस्य दृष्टिगोचरः भवति। कुत्र? तदपि यमुनानद्यां। तत्रापि वैशिष्ट्यमस्ति। अनन्तपद्मनाभस्य पूजा सन्दर्भे आरम्भे सर्वेपि यमुना पूजां कुर्वन्ति। यमुना पूजां कृत्वा तदनन्तरमेव अनन्तपद्मनाभस्य पूजा। तर्हि तादृश्यां यमुनायाम् अक्रूरः श्रीकृष्णम् अनन्तस्य उपरि नाम शेषस्य उपरि पश्यति। तदा आगत्य उपरि पुनः स्नानं समाप्य उपरि आगत्य भगवन्तं प्रार्थयते। तत्र काचित् प्रार्थना एवं रुक्मिणीशविजयः इति कस्मिंश्चन काव्ये विशिष्टरूपेण अस्ति। एतादृशः अक्रूरः परमभक्तः अस्ति। परमभक्तः अक्रूरः कृष्णं प्रार्थयते, भगवन् मम जीवने षड् दोषाः भवेयुः। दोषाः भवेयुः। वयं दोषाः इत्युक्ते षट् दोषाः वर्तन्ते। अरिषड्वर्गः इति वदन्ति। शत्रुरूपेण भवन्ति। कामः, क्रोधः, लोभः, मोहः, मदः, मात्सर्यं। कोऽपि न इच्छति। ते यदि अस्माकं हृदये वर्तन्ते चेत् दूरे भवन्तु इति इच्छन्ति। परन्तु अक्रूरः वदति, मम जीवने कामादयः भवन्तु, कामः, क्रोधः, द्वेषः, लोभः भवतु इति इच्छति। कामः कुत्र? कामः मम भवेत्। कुत्र इत्युक्ते कामस्तेङ्घ्रि युगार्चने, भवतः पादकमलयोः अर्चने मम कामः भवेत् इति। एवं मात्सर्यं। कुत्र मात्सर्यम्? अन्यः कोऽपि मम सखा अस्ति, सः मम अपेक्षया अधिकं पुण्यम् अर्जयन् अस्ति। सः कुत्रापि गत्वा कृष्णकथां शृण्वन् अस्ति। अरे मया तादृशं पुण्यं न प्राप्तं खलु, मयापि तादृशं पुण्यं प्राप्तव्यम् इति विषये मात्सर्यं भवेत्। सः अधिकं धनम् अर्जितवान्, ममापि तादृशं धनं तत्र नास्ति। सः पुण्यार्जनं कुर्वन् अस्ति, तत् पुण्यार्जनं मम नास्ति खलु इति तस्मिन् विषये मात्सर्यं भवेत्। एवं चरितानुकीर्तनसुधापानान् मदः शत्रुषु, क्रोधः भक्त शत्रुषु क्रोधः। कुत्र वा क्रोधः भवेत् इत्युक्ते शत्रुषु क्रोधः भवेत्। रागः भवेत् कुत्र? तव भक्तजनेषु मम रागः नाम अनुरागः, मम स्नेहः तत्र भवेत् इति। एवं रीत्या कामक्रोधादयः मम जीवने भवन्तु इति एकां कथां वक्तुं समयः वर्तते। अस्तु, अनन्तरम् अग्रे गच्छन् सः मथुरां प्रविशन् मार्गमध्ये सः त्रिवक्रां दृष्टवान्। वस्तुगत्या तस्याः नाम किमासीत् वयं न जानीमः, परन्तु सा तु देहेन त्रिवक्रा एव आसीत्। त्रिषु स्थलेषु तस्याः वक्रिमा आसीत् इति कारणेन तां त्रिवक्रा इति वदन्ति स्म जनाः। तस्याः कार्यं किं मथुरापट्टणे इत्युक्ते सा गन्धं स्वीकृत्य
कंसाय प्रतिदिनम् अर्पयति। कदाचित् कृष्णः तत्र आगतवान्, कृष्णः त्रिवक्रां प्रति पृष्टवान्, मह्यं गन्धं ददाति वा? सा त्रिवक्रा वदति, भगवन् त्वदर्थमेव मया अत्र उषितमस्ति, अत्र वासः एतदर्थमेव क्रियते। अहम् इच्छया कंसस्य कृते गन्धं न यच्छामि, यदा कदाचिदपि कृष्णः अत्र आगच्छति तर्हि कृष्णस्य कृते मया गन्धसमर्पणं कर्तव्यम्। किमर्थम् आगच्छति? तस्य मातापितरौ अत्रैव वर्तेते, यदा कदाचिदपि सः मातापितरौ द्रष्टुम् अत्र आगच्छति इति कारणेन तुभ्यं गन्धम् अर्पयितुमेव अत्र अहमस्मि इति कृत्वा सा त्रिवक्रा कृष्णस्य कृते गन्धम् अर्पितवती। कृष्णः तं गन्धं स्वदेहे लेपितवान्। अनन्तरं तां पृष्टवान्, मम कृते गन्धः दत्तः अस्ति, भवत्याः यः कोऽपि क्लेशः अस्ति चेत् वदतु, अहं क्लेशं परिहरामि। सा वदति, अन्यः कोऽपि क्लेशः नास्ति, परन्तु मम देहः एव क्लेशः, तत्रैव क्लेशः अस्ति। तदा कृष्णः किं कृतवान्? अत्यन्तं सुलभेन उपायेन तां रुज्वीं कृतवान्, सुन्दरीं कृतवान्। या त्रिवक्रा आसीत्, कथमासीत् इत्युक्ते तस्याः देहः अत्यन्तं भुग्नदेहः आसीत्। तस्याः पादयोः उपरि स्वकीयपादं स्थापितवान्, तस्याः चुबके स्वकीयं हस्तं संस्थाप्य तां भगवान् उत्थापितवान्। तेन एकेनैव कारणेन सा तदनन्तरम् अत्यन्तं रुज्वी जाता। एवं रीत्या सुलभेन उपायेन केवलं गन्धसमर्पणेन तस्याः विषये भगवान् अनुग्रहं कृतवान्। कश्चन विद्वान् शास्त्रज्ञः एवं वदति, पश्यन्तु, त्रिवक्रा भगवतः कृते एकमेव उपचारं कृतवती। भगवतः कृते प्रतिदिनं षोडशोपचारपूजा कर्तव्या इत्यस्ति। षोडश उपचारपूजासु अन्यतमा पूजा भवति गन्धसमर्पणपूजा। गन्धं समर्पयामि इति भवति। तर्हि एकया पूजया भगवान् गन्धं स्वीकृत्य तस्याः देहे विद्यमानं वक्रिमाणं सः परिहृतवान्, वक्रत्वं सः परिहृतवान्। यदि सर्वैः उपचारैः, षोडशभिः उपचारैः यदि तस्य पूजां कुर्मः, भगवतः पूजां कुर्मः, किं वा फलं लब्धुं शक्यते? तर्हि गन्धस्य समर्पणेन किं फलं लभ्यते? नाम देहे वक्रत्वस्य परिहारः भवति। तर्हि वयं सर्वे एवं चिन्तयामः, तर्हि अहं षोडश उपचारपूजाः न करोमि चेदपि चिन्ता नास्ति। तत्र मध्ये गन्धसमर्पणपूजा न क्रियते चेदपि चिन्ता नास्ति। किमर्थं? मम देहः अत्यन्तं सुन्दरः अस्ति। मादृशः सुन्दरः, मादृशी सुन्दरी लोके कः वा अस्ति, का वा अस्ति इति कारणेन मम कृते गन्धसमर्पणस्य आवश्यकता नास्ति। परन्तु व्यत्यासः अयमेव अस्ति, तस्याः देहे केवलं वक्रत्वम् अस्ति, तस्याः मनः ऋजु आसीत्। अस्माकं देहः पूर्वजन्मनः पुण्यविशेषेण देहः किञ्चिदिव द्रष्टुं योग्यः अस्ति, परन्तु मनः सर्वदा वक्रमेव अस्ति। यः कोऽपि नूतनं वस्त्रं धृत्वा आगतवान्, अरे कुत्र प्राप्तम् अनेन वस्त्रं? वस्त्रमपि चिन्ता नास्ति, वस्त्रविषयेपि चिन्ता नास्ति। यदि कोऽपि हारं धृत्वा आगतवान्, सुवर्णहारं धृत्वा आगतवान् इति चिन्तयन्, तर्हि कुत्र प्राप्तं, कथं धनम् अयं सङ्गृहीतवान् अस्ति, येषु विषयेषु एव अस्माकं मनः गच्छति। अतः यदि जीवने अस्माकं मनसि
विद्यमानं वक्रत्वं परिहर्तव्यं चेत् अवश्यं प्रतिदिनं कृष्णस्य कृते गन्धसमर्पणं कर्तव्यं। न केवलं गन्धसमर्पणं, तस्य कृते प्रतिदिनम् अस्माभिः 16 उपचाराः समर्पणीयाः। तेनैव अस्माकं सर्वे दोषाः मानसिकविकाराः परिहृताः भवन्ति। तदनन्तरं सः अग्रे गत्वा तत्र धनुः आसीत्। कंसस्य अन्तःपुरे किञ्चित् धनुः आसीत्, यच्च धनुः शिवेन प्रदत्तमासीत्। धनुषः उत्सवार्थं सः अत्र कृष्णम् आनीतवान् आसीत्। कृष्णः तत् स्थलं ज्ञात्वा तत्र गतवान्। एकेनैव हस्तेन अत्यन्तम् अनायासेन तद्धनुः भग्नं कृतवान्। तद्धनुः भग्नं कृतवान् इत्यत्र कोऽपि विशेषः नास्ति, परन्तु कंसः तत्र न आसीत्। कृष्णस्य पुरतः कंसः तदा नासीत्। सः आसीत् यत्र कुत्रापि अन्तःपुरे। धनुषः यः भङ्गः, भङ्गेन यः ध्वनिः कंसेन श्रुतः, तेन ध्वनिना तस्मिन् रात्रौ कंसः निद्रामेव न कृतवान्। हृदये मनसि तादृशं भयं तत्र आसीत्। पुनः अपरस्मिन् दिने परेद्युः सः कृष्णेन सह युद्धं कृत्वा युद्धे मरणं प्राप्नोति। तत्र विषयः कोऽपि नास्ति, परन्तु तत्र कंसस्य स्थाने सः अक्रूरं स्थापयति। अक्रूरं सिंहासने उपवेशयति। अनन्तरं कारागृहे बद्धौ मातापितरौ कारागृहात् मोचयति। मोचयित्वा सः कृष्णः मातापित्रोः समीपे कानिचन वाक्यानि वदति। तानि वाक्यानि अस्माकं जीवने अत्यन्तम् उपदेशदायकानि वाक्यानि वर्तन्ते। सः उवाच पितरौ एत्य साग्रजस् सात्वतरुषभः प्रश्रयावनतः प्रीणन् अम्ब तातेति सादरम्। अत्यन्तं विनयेन मातापित्रोः समीपं गत्वा वदति। आवयोः जीवने, बलरामकृष्णयोः जीवने तत्र मातापित्रोः लालनं नाम एकस्य मनुष्यस्य जीवने एतत् सौभाग्यं भवति। सः स्वकीय बाल्यकाले मातापितृभ्यां सह वसति, अनन्तरं यत्र कुत्रापि गच्छति, परन्तु शैशवावस्थायां यदि मातापितृभ्यां सह वसति तत् तस्य जन्मनः सार्थक्यं। सः न लब्धः। तादृशः पुण्यविशेषः आवयोः जीवने न लब्धः। ततः अग्रे गत्वा किञ्चित् वदति। सर्वार्थसम्भवो देहः जनितः पोषितो यतः न तयोर्याति निर्वेशं पित्रोर्मर्त्यः शतायुषा। केचन वदन्ति मातापित्रोः विषये सर्वदा द्वेषं कुर्वन्ति। किमर्थं द्वेषः? अयो मम पिता मम कृते किं वा दत्तवान् अस्ति? एकं गृहं नास्ति, क्षेत्रं नास्ति, स्थलं नास्ति, धनं नास्ति, किमपि न दत्तवान् मम पिता इति मातापित्रोः विषये विना कारणं द्वेषं कुर्वन्ति। परन्तु अत्र कृष्णः वदति धनं न दत्तवन्तः चिन्ता नास्ति, गृहं न दत्तवन्तः, क्षेत्रं न दत्तवन्तः, स्थलं न दत्तवन्तः चिन्ता नास्ति, भोः देहं दत्तवन्तः खलु। सर्वार्थसम्भवो देहः, एतादृशः देहः दत्तः अस्ति। अनेन देहेन भवान् इदानीं पुण्यं सम्पादयितुं शक्नोति, धनं सम्पादयितुं शक्नोति, उत्तमस्थाने उपवेष्टुं शक्नोति। सर्वस्यापि मूलं किं? देहः। यश्च देहः ताभ्यां मातापितृभ्यां दत्तः अस्ति, तादृशः देहः याभ्यां दत्तः वर्तते तयोः कृते किं वा वयं प्रत्यर्पयितुं समर्थाः इत्युक्ते शतायुषापि अस्माकं समग्रेण आयुषा यत्किञ्चित् कुर्मश्चेत् किमपि वयं प्रत्युपकर्तुं न शक्नुमः। यस्तयोरात्मजः कल्पः आत्मना च धनेन च वृत्तिं न दद्यात् तं प्रेत्य स्वमांसं खादयन्तिः। यदि कोऽपि पुरुषः
मातापित्रोः सेवां सर्वदा कुर्यात्। यावत्पर्यन्तं मातापितरौ भवतः तावत्पर्यन्तं तयोः शुश्रूषां सः कुर्यात्। नो चेत् सः पुत्रः एव न भवति। पुत्रः चेत् अवश्यं त्रीणि कर्माणि कुर्यात्। जीवतोः वाक्यकरणात् यावत्पर्यन्तं तौ जीवन्तौ वर्तेते तावत्पर्यन्तं तयोः वाक्यश्रवणं। प्रत्यब्धं भूरिभोजनात् तयोः मरणानन्तरं वर्षे वर्षे श्राद्धादिकं कर्तव्यम्। गयायां पिण्डदानाच्च जीवने एकवारं वा तीर्थयात्रां कृत्वा गयाक्षेत्रे श्राद्धं कर्तव्यम्। एतानि त्रीणि कर्माणि करोति चेदेव सः पुत्रः भवति। अत्र वदन्ति, कृष्णः वदति मातापित्रोः सेवां सर्वदा कुर्यात्। कथम्? आत्मना च धनेन च। प्रथममुक्तम् आत्मना, अनन्तरं धनेन। केचन दुष्टाः एवमपि भवन्ति, मातापितरौ वृद्धाश्रमं प्रेषयन्ति। अहं धनं यच्छन् अस्मि खलु, मासे मासे धनं ददामि, तर्हि इतः अन्यत् किं वा अहं कर्तुं शक्नोमि? अतः उक्तं धनं दातव्यं, परन्तु आत्मना च धनेन च। प्रथमं स्वेन आत्मना सेवां करोतु, अनन्तरं धनम् अर्पयतु। यदि सः एतादृशीं सेवां मातापित्रोः विषये न करोति, यदि तादृशः पुरुषः वा स्त्री वा मृतः भवति, तस्य मांसं भक्षयितुं शुनकाः अपि अग्रे न गच्छन्ति। शुनकाः अपि जीवने कञ्चन सङ्कल्पं कृतवन्तः भवन्ति, एतादृशस्य मांसम् अस्माभिः न भक्षितव्यं। यः मातापित्रोः सेवां न कृतवान्, केवलं स्वदेहस्यैव परिपोषणं कृतवान्, तस्य मांसं वयं न भक्षयेम इति शुनकाः, कुक्कुराः तेपि एवं चिन्तयन्ति। अतः अवश्यं मातापित्रोः सेवा प्रत्येकेनापि पुरुषेण कर्तव्या इति कश्चन विषयः। वदति, मातरं पितरं वृद्धं भार्यां साध्वीं सुतं शिशुं गुरुं विप्रं प्रपन्नं च कल्पः अबिभ्रत् श्वसन् मृतः। यः मातापित्रोः पोषणं कर्तुं न शक्नोति, अथवा भार्यायाः पोषणं कर्तुं न शक्नोति, शिशुः स्वसुतः शिशुः अस्ति, शिशोः सुतस्य पुत्रस्य पोषणं कर्तुं न शक्नोति, अथवा गुरोः पोषणं कर्तुं न शक्नोति, तादृशः पुरुषः शवप्रायः भवति। सः केवलं श्वासोच्छ्वासौ कुर्वन् अस्ति केवलं, परन्तु सः वस्तुगत्या मृतप्रायः एव अस्ति इत्यादिकं सर्वम् उक्त्वा श्रीकृष्णः स्वमातापित्रोः क्षमां याचते। अनन्तरं तौ वसुदेवदेवक्यौ कृष्णबलरामयोः कृते उपनयनं कृतवन्तौ। तदनन्तरं श्रीकृष्णः गुरुकुले वासं कर्तुम् आरभते। तर्हि कृष्णस्य गुरुकुलवासः कथमासीत्, सः कीदृशीं गुरुदक्षिणां दत्तवान् इत्यादि विषयान् वयम् अग्रिमकक्षायां पश्यामः। शान्तिमन्त्रम् एकं पठित्वा समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। हरिः ओम। सर्वेभ्यो नमस्काराः। धन्यवादाः। धन्यवादः। धन्यवाद धन्यवाद।